पूर्णादपि परापत सुपर्णा पुन्नावतं स्वाहा इदं कुर्णे। ओम पूर्णादपि परापत सुपर्णा पुन्नावतं स्वाहा इदं कुर्णे। আর কে দেবে? তিনটা। দেবো কি? তোকে দেবো? आसनं नमः पंचदेवताभ्यो पादासनं नमः पंचदेवताभ्यो पाद्यासनं पाद्य अर्घ्यं स्वाहा। ॐ आयुर्देहे जसो देहि श्रियम देहि तुमेव च पुत्र पौत्रमंगश्च देहि मे गणनायकाः। मेघा सिन्धु सागर समुद्राश्च तोरा तस्मै त्वयात्मने नमः। सूर्य सोमगणकाय जीव शुक्र किराहवो केतुरेते प्रयच्छन्तु ममायुर्बलमोरुतमम्। वरुणनील धनाधिप शङ्कर पद्मध्वनिस्तानन्त मां सर्वदा स्थाने स्तुति नमस्तुभ्य रूपा सख्यप्रदायिनी स्थानकाम प्रदे देवी सदा मङ्गलकारिणी। ग्रामदेवताभ्यो नमः पंचदेवताभ्यो वय चरणारविन्द जुगले पुष्पाञ्जलि समर्पयामि। भूइति मन्त्रस्य शरीरात्मा ऋषि प्रकृति छन्द शब्दमय देवता श्री अग्नि पंचाक्षर मन्त्रस्य नमस्ते वेदवानं ज्ञानरूपाय चक्षुषे सहस्रधारयं सहस्रमूर्तवे सहस्रशिरसि बाहवे नमस्ते वेदवानं ज्ञानरूपाय चक्षुषे मणिभद्रं कर्णभ्यं नमस्ते वेदवानं ज्ञानरूपाय चक्षुषे। ॐ भुवैदं भुवैति मन्त्रस्य शरीरात्मा ऋषिः प्रकृति छन्दः सप्तमय देवता बीजं नमस्ते वेदवानं ज्ञानरूपाय चक्षुषे नमो दिव्यै महादिव्यै नमः प्रकृतिरूपिणी नमस्ते वेदवानं ज्ञानरूपाय चक्षुषे सहस्रधारयं सहस्रमूर्तवे सहस्रशिरसि बाहवे नमस्ते वेदवानं ज्ञानरूपाय चक्षुषे सहस्रधारयं सद्यन्ति सूर्यं दिव्यं चक्षुरावतं समपरिविघ्नमस्तु नमो दिव्यै महादिव्यै। ओम गं गणनात्वां गणपतिं हवामहे निधिनाथं निधिपतिं हवामहे वसो स्तंभनमसि वरुणस्य स्तंभ सजन्यस्तवरुणाय स्वाहा इदं वरुणाय। ओम आकृष्टे रसा वर्तमानुनिवेशनम् अत्यन्त हिरण सविता रथेन्द्रवदनादित्यादि नवग्रहभ्यो स्वाहा इदं आदित्यादि नवग्रहभ्यो। ओम त्रातारमिन्द्रं नवितारमिन्द्रं हवे हवे सुसुरमिन्द्रं स्वाहा इदं इन्द्रादसतिगोपालभ्यो। ओम नमो भगवते तुभ्याय जातवेदाय स्वाहा इदं पंचदेवताय। ओम सहस्र दद्यन्ति सूर्यं दिव्यं चक्षुरावतं सं परिविघ्नाय स्वाहा इदं परिविघ्नाय। ओम नमस्ते व्रतवानं ज्ञानरूपाय चक्षुषे मणिभद्रं ज्योतितं मया मुकुन्देतं भाभाग विनाशकारकं प्रभु। नमस्ते व्रतवानं सन्त पद्माय लोकश्चैव गृहाणं परमेश्वराय मया निवेदितं भगवत्या मम कल्याणहेतवे चरणास्तकमलभ्यं सहस्रधारायं सद्यन्ति सूरय दिव्यं चक्षुरावतं सं परिविघ्नमस्तु। सहस्रधाराय सहस्रमूर्तवे सहस्रशिरसि बाहवे। শুধু ব্রিজ হয়ে যাবে। 350 କମ୍ ରେଟ୍ ଅଛି, କିନ୍ତୁ ପୁରା ଦେବି ହେଉଛି টাকা ପୁରା ଗୁଆ ଘିଅ ସ୍ମେଲ୍ ଗୁଆ ଘିଅ। संग परिविघ्नमस्तु। सहस्रे स्वाहा इदं सद्यन्ते सुराय। ओम तदविष्टं परं पदं सदा पश्यन्ति सुराय दिव्यः चकुराततं विष्णवे स्वाहा इदं नारायणाय। ओम तदविष्टं परं पदं सदा पश्यन्ति सुराय स्वाहा इदं नारायणाय। ओम तदविष्टं परं पदं सदा पश्यन्ति सुराय स्वाहा इदं नारायणाय। ओम तदविष्णु परम पदं सदा पश्यन्ति सूरय स्वाहा इदं नारायणाय। ओम तदविष्णु परम पदं सदा पश्यन्ति सूरय स्वाहा इदं नारायणाय। ओम तदविष्णु परम पदं सदा पश्यन्ति सूरय स्वाहा इदं नारायणाय। ओम नमस्ते वृद्धबालं ज्ञानरूपाय चक्षुषे त्र्यम्बकाय महारुद्राय स्वाहा इदं महारुद्राय। ओम त्र्यम्बकाय महारुद्राय स्वाहा इदं महारुद्राय। ओम त्र्यम्बकाय महारुद्राय स्वाहा इदं त्र्यम्बकाय महारुद्राय। ओम नमस्ते वृद्धबालं सहस्रधाराय सजन्ति सूरय स्वाहा इदं मा विरोधादिव्यै। ओम उत्तिष्ठ पुंसिकिं सपेसि भयमे समुपस्थितं नरि सख्यम असख्यं दुर्दुर्गे भगवति समनाय विरोधादिव्यै स्वाहा इदं विरोधादिव्यै। ओम नमस्ते वृद्धबालं ज्ञानरूपाय चक्षुषे मणिभद्रं कर्णभाय स्वाहा इदं कर्णभ्याय। ओम सहस्रधाराय सहस्रमूर्तवे सहस्रशिरसि बाहवे नमस्ते वृद्धबालं सहस्रधाराय नमः दिव्यै महादिव्यै नमः प्रकृतिरूपिणी स्वाहा इदं नियताय। ओम मा तारिणी दिव्यै स्वाहा इदं तारिणी दिव्यै नमस्ते वृद्धबालं ज्ञानरूपाय चक्षुषे स्वाहा इदं। ओम सच्चिदानंद सद्गुरु श्री साईनाथ महाराजाय स्वाहा इदं साईनाथ महाराजाय। ओम प्रेम सत्यं ज्ञानरूपाय सिद्धिदाताय सिद्धिसायभ्यो स्वाहा इदं सिद्धिसायभ्यो। ओम नमस्ते सत्यं योगी सायभ्यो स्वाहा इदं योगी सायभ्यो। ओम नमस्ते वेदवानं ज्ञानरूपाय चक्षुषे महापुरुष सहस्र सत्यं श्रेय श्री सद्गुरु साईभ्यो स्वाहा इदं सद्गुरु साईभ्यो। नमस्ते वेदवानं ज्ञानरूपाय चक्षुषे मणिभद्रं कर्णभ्यं नमस्ते वेदवानं सहस्रमानाय सत्यं श्रेय श्री सिद्धि साईभ्यो स्वाहा इदं सिद्धि साईभ्यो। ओम नमस्ते सहस्र सत्यं श्रेयं दिव्यं चक्षुरावतंसं मणिविघ्नमस्तके श्री श्रीनाथाय स्वाहा इदं श्रीनाथाय। ओम नमस्ते वृद्धबालं ज्ञानरूपाय चक्षुषे मणिभद्रं कर्णभ्यो नमस्ते ओम गुरुभ्यो सहस्र परम गुरुभ्यो स्वाहा इदं परम गुरुभ्यो। ओम नमस्ते त्रैलोक्यनाथाय साईभ्यो स्वाहा इदं त्रैलोक्यनाथाय साईभ्यो। नमस्ते वृद्धबालं सहस्र सजन्ति श्रेयं दिव्यं चक्षुषे श्रेयं ज्ञानरूपाय ओम श्री महासाईभ्यो स्वाहा इदं महासाईनाथाय। नमः सद्यन्ति श्रेयं दिव्यं चक्षुरावतंसं परिविघ्नमस्तु। नमस्ते वृद्धबालं स महासाईनाथाय स्वाहा इदं महासाईनाथाय। ओम ज्ञानरूपाय चक्षुषे मणिभद्रं कर्णभ्यो सहस्रधाराय सहस्रमूर्तवे स्वाहा इदं सहस्रमूर्तवे। ओम नमो भगवते सहस्र सद्यन्ति श्रेयं ज्ञानरूपाय चक्षुषे श्री सद्गुरुनाथाय स्वाहा इदं सद्गुरुनाथाय। नमस्ते वृद्धबालं सहस्रधाराय सद्यन्ति श्रेयं दिव्यं चक्षुरावतंसं परिविघ्नमस्तु। नमस्ते वृद्धबालं सहस्रधाराय ज्ञानरूपाय गुरुभ्ये स्वाहा इदं गुरुभ्ये। ओम नमस्ते अम्बे अंबिकं बालिकेन मनसे कस्तनं ग्रामदेवताय स्वाहा इदं ग्रामदेवती श्री वासुदेवी। अम्बे अंबिकं बालिकेन मनसे कस्तनं सहस्रिकं सुदरे ज्ञानपलवासिने खण्डुरे देवी स्वाहा इदं खण्डुरे देवी। ओम अम्बे अंबिकं बालिकेन मनसे कस्तनं सहस्रिकं सुदरे ज्ञानपलवासिने भगवत्सेन वीरबाहुति देवी स्वाहा इदं वीरबाहुति देवी सुवर्णमुखी देवी स्वाहा इदं सुवर्णमुखी देवी। वासुदेव देवी स्वाहा इदं वासुदेव देवी। अद्य मा हिंगुळा देवी स्वाहा इदं हिंगुळा देवी। नमस्ते जगन्नाथ तदविष्णुकपालमपद सदा पश्यन्ति सूरय दिव्यं चक्षुराथं विश्वमैत्रिविधायकं विश्वसेव्यं परमात्माश्च जगन्नाथाय स्वाहा इदं जगन्नाथाय। वन्दे विभुं जगन्नाथं विश्वमैत्रिविधायकं सद्यन्तिश्राय स्वाहा इदं बलभद्रदेवाय। ओम नमो भगवते स्वाहा इदं सुभद्रिकां कां कान्तलवासिना सुभद्रिकाय स्वाहा। କଳାକାଚଣ୍ଡୀ ଅଛି କଳାକାଚଣ୍ଡୀ ଠାକୁରାଣୀ। ଆଚ୍ଛା। ମହମଟା ଅଧିକ ରହିଛି। ଏଇଟା ପଡ଼ିଲେ କ୍ୟାନ୍ସର ହେଇଯିବ ଜାଣିଛ ନା? ପଡ଼ିଲେ ମାନେ ଆମେ ପଡ଼ୁଛେ ବାତାବରଣ କ'ଣ ପାଇଁ? ଶୁଦ୍ଧ ହେବା ପାଇଁ, କିନ୍ତୁ ଇଏ ଶୁଦ୍ଧ କରିବନି, କ୍ଷତି କରିବ। ସେ କିଛିଟା ଲୋକଙ୍କୁ ଏ ଗରମ 1/2 କିଲୋ ଜାଗାରେ 50 ଲେଖା 25 ଲେଖା ଗୁଆ ଘିଅ ପଡ଼ କିନ୍ତୁ। ଗୁଆ ଘିଅ ଆସୁନି ନା ଆମର? ଯଜ୍ଞ ଫଜ୍ଞ ହେଲେ ଏ ହରିସା ପାଖରୁ ନେଇ ଆସେ ପିଓର ଗୁଆ ଘିଅ, ସେ କିଣିକି ଦିଏ ଦୋକାନରେ। ସେଠି ମିଲାବଟ କରିବେନି ଯାହା। ନା, ସିଏ ଆଣେ, ସେ ପାଖରେ କିଏ ଲୋକ ରଖୁଛନ୍ତି, ତାଙ୍କର ସବୁ ମଗେଇଦିଏ ସେ ଆମ ପାଇଁ ସ୍ପେଶାଲ। 1000 ଟଙ୍କା ନେଇ କିଣିଲେ ଦେବୀ କହୁଛନ୍ତି, ସିଏ ବି ଅଏଲ ଭାଗ ରହୁଛି। ଦେବୀ ଭଲ ଆସୁନି। ସେଠି ବସ, ତଳେ ବ। କଳା କାଚଣ୍ଡି। ଅମ୍ବିକಂ ବାଳିକନମନତିକ ହସनं ସ୍ୱସ୍ତ୍ରୀକଂ ସୁଭଦ୍ରକଂ କାଞ୍ଚଲବାସିନୀ କଳାକାଚନାମ ଧ୍ୟେୟସ୍ୟं ସ୍ୱାହା। ଇଦं ସଜ୍ଜନ୍ତି ସୁରୟ। ଆଉ କିଏ ଅଛନ୍ତି? ଖଇଁଚରା ଭାଇ।